अजेयः परशुः पुन्द्रः शम्भुर्देवावृधो नघः देवाह्वयः सुप्रतिमः सुप्रतीको बृहद्रथः महोत्साहो विनीतात्मा सुक्रतुर्नैषधो नलः सत्यव्रतः शान्तभयः सुमित्रः सुबलः प्रभुः जानुजङ्घो नरण्योर्कः प्रियभृत्यः शुभव्रतः बलबन्धुर्निरामर्दः केतुशृङ्गो बृहद्बलः धृतकेतुर्बृहत्केतुर्दीप्तकेतुर्निरामयः अविक्षिप्त प्रबलो धूर्त कृतबन्धुर्दृढेशुद्धिः महापुराणसम्भाव्य प्रत्यङ्गः परहा श्रुतिः एते चान्ये च बहवः शतशोऽथ सहस्रशः श्रूयन्ते युतशश्चान्ये सङ्ख्याताश्चापि पद्मशः हित्वा सुविपुलान् भोगान् बुद्धिमत्तो महाबलाः राजानो निधनं प्रोक्ता तव पुत्रैर्महत्मनाः महत्तमाः येषां दिव्यानि कर्माणि विक्रमस्त्याग एव च महात्म्यमपि चास्तिक्यं सत्यता शौचमार्जवम् विद्वद्भिः कथ्यते लोके पुराणैः कविसत्तमैः सर्वर्धिर्गुणा सम्पन्नास्ते चापि निधनं गताः तव पुत्रा दुरात्मानः प्रतप्ताश्चैव मन्युष्णा लुब्धा दुर्वृत्तभूयिष्ठा न तान् शोचितुमर्हसि श्रुतवानसि मेधावी बुद्धिमान् प्रज्ञसम्मतः येषां शास्त्रानुगा बुद्धिर्न ते मुह्यन्ति भारत निग्रहानुग्रहौ चापि विदितौ ते नराधिप नात्यन्तमेवानुवृत्तिः श्रूयते पुत्ररक्षणे भवितव्यं तथा तच्च नातः शोचितुमर्हसि दैवं प्रज्ञाविशेषेण को निवर्तितुमर्हति विधातृविहितं मार्गं न कश्चिदति वर्तते कालमूलमिदं सर्वं भावाभावौ सुखासुखे कालः पचति भूतानि कालः संहरति प्रजा निर्दहन्तं प्रजा कालं कालः शमयते पुनः कालो विकुरुते भावान् सर्वान् लोके शुभाशुभान् कालः संक्षिप्यते सर्वाः प्रजा विसृजते पुनः कालः सर्वेषु भूतेषु चरत्यविधृतः समः अतीतानागता भावा ये च वर्तन्ति सम्प्रतम् तान् कालनिर्मितान् बुद्ध्वा न संज्ञाहातुमर्हसि सूत उवाच अत्रोपनिषदं पुण्यां कृष्णद्वैपायनो ब्रवीत् भारताध्ययनात् पुण्यात् अपि पादमधीयतः श्रद्धधानस्य पुनयन्ते सर्वपापान् यशेषतः देवर्षयो यत्र पुण्या ब्रह्मराजर्षयस्तथा कीर्ति
अत्यन्ते शुभकर्माणस्तथा यक्षमहोरगाः।